अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः। तत्र इदानीं 69 कारिका 69-70 अपि अभवत्। कार्यत्वे नित्यतायां वा केचित् एकत्ववादिनः, कार्यत्वे नित्यतायां वा केचित् नानात्ववादिनः। एतदपि एषा कारिका अपि समाप्ता। इदानीं 71 कारिका। तत्र वस्तुतः कारिकात्रयं मिलित्वा अहम् उक्तवान् आसम्, कारिकात्रयं मिलित्वा 70, 71, 72 मीमांसकमतं प्रतिपादयति इति अहम् उक्तवान्। तर्हि प्रथमं तत्र उक्तं 70 विवरणं जातं, 70तमः श्लोकः। इदानीम् 71 शब्दनित्यतावादि मीमांसकमतेन शब्दानाम् एकत्वं वर्णयन् आह इति उक्तम्। अर्थात् ते शब्दनित्यतावादिनः सन्ति के मीमांसकाः। तर्हि तेषां शब्दम् एकः अस्ति, तर्हि शब्दः नित्यम् एकं, शब्दं नित्यम् एकं, नित्यम् अनेकं, कार्यम् एकं, कार्यम् अनेकम् इति वयं चत्वारि पक्षाणि तत्र दृष्टवन्तः। अन्तिमवर्गे वयं तावत्पर्यन्तं चर्चां कृतवन्तः। एवं शब्दं पुनः एकम् अस्ति, अनन्तरम् अनेकम् अस्ति इति वादद्वयम् अस्ति चेदपि तत्र शब्दनित्यतां समर्थयति। शब्दनित्यतावादि मीमांसकमतेन शब्दानाम् एकत्वं वर्णयन् आह, शब्दानाम् एकत्वं प्रतिपादयति। इदानीं शब्दनित्यतावादि मीमांसकमतेन शब्दानाम् एकत्वम् इत्युक्ते नित्यम् एकम् इति विषयः। कारिकां पठामि, एकनिमेषः। तत्र एतावत्पर्यन्तम् अभवत्। अस्तु, एकवारं पठित्वा अग्रे गच्छामः। कारिकां पठित्वा अग्रे गमनम्। पदभेदेऽपि वर्णानाम् एकत्वं न निवर्तते। वाक्येषु पदमेकं च अप्युपलभ्यते। भिन्नेषु अपि उपलभ्यते। पुनरेकवारं। पदभेदेऽपि वर्णानाम् एकत्वं न निवर्तते। एकत्वं न निवर्तते। वाक्येषु पदमेकं च भिन्नेष्वप्युपलभ्यते। एवं कारिका अस्ति। कारिकायाः तत्र कारिकायाः पदच्छेदं पश्यामः। पदच्छेदानन्तरं निर्णयं पश्यामः। पदच्छेदे तु एवमस्ति, पदभेदे अपि, पदभेदेऽपि, पदभेदे अपि वर्णानाम् एकत्वं न निवर्तते। पदभेदे अपि वर्णानाम् एकत्वं न निवर्तते इति उक्तम्। वाक्येषु पदमेकं च भिन्नेषु अपि उपलभ्यते इति उक्तम्।
वाक्येषु पदमेकं पदम् एकं च भिन्नेषु अपि उपलभ्यते इति पदच्छेदः। तदनन्तरम् इदानीं वयं तस्य विवरणं पश्यामः। विवरणं कथं भवति पश्यामः। पदभेदे अपि तेषु तेषु इति शब्दः अत्र नास्ति, अस्माभिः योजनीयं। तेषु वर्णानाम् एकत्वं न निवर्तते। तेषु वर्णानाम् एकत्वं न निवर्तते इति अस्ति। पदभेदेपि भिन्नभिन्नपदानि भवन्ति। तथापि यदा उदाहरणाय अश्वः, अर्कः, अर्थः, एते सर्वे भिन्नभिन्नपदानि भवन्ति। अश्वः न अर्कः, अर्कः न अर्थः, अर्थः न अश्वः। पदभेदः अस्ति, भिन्नभिन्नपदानि सन्ति एतानि। तथापि यदा अत्र पदानां भेदत्वम् अस्ति चेदपि तेषु पदेषु इति अध्याहर्तव्यं। तेषु पदेषु वर्णानाम् एकत्वं न निवर्तते। अर्थात् अर्कः इत्यत्रापि अकारः अस्ति, अश्वः इत्यत्रापि अकारः अस्ति, अर्थः इत्यत्रापि अकारः अस्ति। तर्हि वर्णानाम् अकारवर्णानाम् एकत्वं तद् सर्वत्र अकारः अस्ति। अश्वः इत्यत्रापि अकारः अस्ति, अर्कः इत्यत्रापि तत्र अस्ति। तर्हि अकारादीनाम् एकत्वं स एक एव अकारः, स एव अयम् अकारः इति प्रतीतिः जायते यदा अश्वः इति शब्दः उक्तः। तदनन्तरं वयं सत्वरम् अर्कः इति शब्दं वदामः। अरे तत्र प्रथमम् अश्वः इत्यत्र यः अकारः श्रुतः स एव अयम् अकारः अत्रापि श्रूयते यद् अश्व इत्यत्र श्रुतं। यः अकारः अश्व इत्यत्र श्रुतः स एव अकारः, स एव अयम् अकारः इति प्रतीति भवति। स्वयं देवदत्तः इव स एव अयम् अकारः इति प्रतीतेः तदेव महाभाष्ये अय्युण् सूत्रस्य सन्दर्भे एकत्वाद् अकारस्य सिद्धम् इति अस्ति। तत्र जातिपक्षः वा व्यक्तिपक्षः वा अय्युण् सूत्रस्य अस्ति इति चर्चा अस्ति। एकत्वाद् अकारस्य सिद्धम् इति तत्र वार्तिकमस्ति। यदा भवन्तः ज्येष्ठाः सन्ति ते पठितवन्तः। तत्र पस्पशान्निकानन्तरं प्रत्याहारान्निके अय्युण् सूत्रस्य विवरणसन्दर्भे एकत्वाद् अकारस्य सिद्धम् इति वार्तिकमस्ति। तस्मात् तत्र एक एव अकारः, एतदेव उदाहरणं तत्रापि दत्तमस्ति। अर्कः, अश्वः, अर्थः इत्यत्र एकत्वमस्ति अकारस्य, तत्र सर्वत्र उपलभ्यते एषः। तर्हि तेन तस्य एकत्वम् अकारादिवर्णानाम् एकत्वं न निवर्तते इत्युक्ते तस्य किं तन्न एकत्वं नष्टं न भवति इत्यर्थः। एकत्वस्य हानिः नास्ति इत्यर्थः। वर्णानाम् एकत्वं तत्र अस्ति एव। स एव पुनरपि एकवारं पदभेदेपि तेषु वर्णानाम् एकत्वं न निवर्तते। वर्णनित्यतावादिनः भवन्ति एते। शब्दनित्यता नाम एतेषां मीमांसकानां वर्णनित्यता अस्ति। तत्र तस्मादेव वर्णस्फोटवादिनः भवन्ति मीमांसकाः। तेषां महत्त्वपूर्णं सिद्धान्तं नाम वर्णस्फोटः इति अस्ति। वैयाकरणानां तु वाक्यस्फोटः अस्ति इति भेदः। वैयाकरणाः अपि शब्दनित्यतावादिनः परन्तु स्फोटवादिनः, परन्तु अस्माकं वर्णनित्यता नास्ति। वैयाकरणानां तु वाक्यस्फोटवादिनः। वाक्यं नित्यं, पदं वा वर्णः वा नित्यं नास्ति, वाक्यं नित्यं भवति इति वाक्यनित्यवादिनः भवन्ति वैयाकरणाः। मीमांसकाः तु तथा नास्ति, ते वर्णनित्यवादिनः, वर्णनित्यतावादिनः। यदा एवमेवं यदा पश्यतु, इदानीं भिन्नभिन्नपदेषु वर्णस्य एकत्वं वयं द्रष्टुं शक्नुमः।
एवमेवं भिन्नभिन्नवाक्येषु पदमेकम् अपि उपलभ्यते। एकं पदं तत्रापि उपलभ्यते भिन्नभिन्नवाक्येषु। यदा उदाहरणाय रामराजः आगतवान्, रामनाम जपं कृतवान्, रामलीलां दृष्टवान् इति वाक्यत्रयम् उक्तं मया। त्रिषु वाक्येषु अपि रामशब्दः अस्ति एव। त्रिषु वाक्येषु अपि एवं भिन्नेषु अपि वाक्येषु, उदाहरणाय एतद् वाक्यत्रयं रामराजः आगतः, रामनाम जपः जातः, अन्यथा रामलीलां दृष्टवन्तः। किमपि रामराजः आगतः, रामनाम जपं कृतवान्, रामलीलां दृष्टवान्, सर्वत्र रामशब्दः अस्ति। भिन्नेषु वाक्येषु वाक्यं भिन्नमस्ति। त्रीणि वाक्यानि भिन्नानि वाक्यानि सन्ति, समानार्थता नास्ति, भिन्नभिन्नवाक्यानि। तथापि तत्र किमस्ति, एवं भिन्नेषु अपि वाक्येषु एकं पदम्, अत्र त्रिषु उदाहरणेषु रामः इति पदम्, अत्र त्रिषु उदाहरणेषु रामः इति पदम् एव उपलभ्यते, तदेव दृश्यते। प्रथमवाक्येपि सः शब्दः अस्ति, द्वितीयवाक्येपि तत्पदं दृश्यते, तृतीयवाक्येपि तत्पदं दृश्यते। तेन तत्र किमस्ति, तदपि सत्यमस्ति इति। एवं गौः गवयः गानम् अथवा पद्यं परीक्षा पठनम्, एतत् सर्वं वयं पश्यामः। अर्कः, श्वः, अर्थः, एतेषु सर्वेषु पदभेदः अस्ति चेदपि गकारः वा भवतु, पकारः वा भवतु, अकारः वा भवतु, तेषां वर्णानां भेदः नास्ति। गौः, गवयः, गगनम् इति पदत्रयं भिन्नं भिन्नं, परन्तु गकारः एकः। पद्यं, परीक्षा, पठनम् इति शब्दत्रयं, परन्तु तत्र पकारः समानः, एकः एव। एवमेव अर्कः, अश्वः, अर्थः इति उदाहरणानि। तत्रापि एवमेव अकारस्य एकत्वं भवति। तर्हि एकत्वात् अकारस्य सिद्धम् इति भाष्यवचनम् अत्र प्रमाणम्। एकत्वात् अकारस्य सिद्धम् इति भाष्यवचनं प्रमाणम्। एवमेव अपरत्रापि यदा गामानय, गां बधान, गां नय इति वाक्यत्रयं किं किमस्ति, गामानय, गां बधान, अनन्तरं गां नय इति उदाहरणेषु अपि वाक्यं भिन्नं भिन्नम् अस्ति चेदपि तत्र एकमेव गोपदं त्रिषु वाक्येषु अपि दृश्यते। एकमेव गोपदं त्रिषु वाक्येषु अपि दृश्यते इत्यर्थः। अर्थात् अत्र एतेषु उदाहरणेषु पदं भिन्नम् अस्ति चेदपि वर्णानाम् एकत्वं, वाक्यं भिन्नम् अस्ति चेदपि पदानाम् एकत्वं दृश्यते इति एकत्वविवरणस्य आरम्भः कृतः। वर्णनित्यता अथवा तत्र नित्यम् एकम् इति मतस्य उपस्थापनं कृतवान्। अत्र पश्यतु, नित्यतापि अस्ति, एकतापि अस्ति। नित्यतापि दर्शयति, एकत्वमपि दर्शयति। अर्थात् अत्र एवमस्ति, पदभेदेपि वर्णैकत्वम् इव वाक्यभेदेपि पदैकत्वम् एव एवम् इति एवेति भावः इति। पदभेदेपि वर्णैकत्वमिव वाक्यभेदेपि पदैकत्वमेव पदैकत्वमेवम् इति एवेति भावः इति अत्र एतस्य कारिकायाः आशयः। एषा कारिका तदेव नित्यम् एकम् इति पक्षम् उपस्थापयति। नित्यम् एकम् इति पक्षम् उपस्थापयति। तर्हि अन्वयः, पदभेदे अपि तेषु वर्णानाम् एकत्वं न निवर्तते। एवं भिन्नेषु अपि वाक्येषु एकं पदम् एव उपलभ्यते। एकं पदम् एव उपलभ्यते इति तत्र तस्य विवरणम् अस्ति। तावदेव विवरणं करणीयमस्ति। एतस्य कारिकायाः बहु विवरणं किमपि नास्ति, सामान्यविवरणमेव अस्ति।
अत्यन्तलघुकारिका अस्ति। अस्पष्टः अर्थः। 170तमकारिका पठामि अहं। पदभेदेऽपि वर्णानां पदभेदेऽपि वर्णानाम् एकत्वं न निवर्तते। एकत्वं न एकत्वं न निवर्तते। वाक्येषु पदमेकं च वाक्येषु पदमेकं च भिन्नेष्वप्युपलभ्यते। भिन्नेषु अपि उपलभ्यते। पदभेदेऽपि वर्णानाम् एकत्वं न निवर्तते। वाक्येषु पदमेकं च भिन्नेष्वपि उपलभ्यते इति तदुक्तं। तदनन्तरं पुनः वर्णं नित्यमस्ति इति मीमांसकमतम् उपस्थापयति अग्रिमकारिका। एवं वर्णातिरिक्तं पदं पदातिरिक्तं च वाक्यं स्यात् इत्यतः आह। तर्हि एवं चेत् वर्णातिरिक्तं पदमिति अस्ति वा पदातिरिक्तं वाक्यमिति अस्ति वा इति प्रश्नः। तर्हि तस्मिन् विषये तत्र आचार्यस्य मतं तत्र तथा नास्ति इति वर्णमेव नित्यमस्ति इति आचार्यः अत्र प्रतिपादयितुम् आरम्भं करोति। वर्णनित्यम् न वर्णव्यतिरेकेण पदमन्यच्च विद्यते। वाक्यं वर्णपदाभ्यां च व्यतिरिक्तं न किंचन। पुनरेकवारं न वर्णव्यतिरेकेण पदमन्यच्च विद्यते। वाक्यं वर्णपदाभ्यां च व्यतिरिक्तं न किंचन। अत्र म्यूट करोतु। न वर्णव्यतिरेकेण पदम् अन्यच्च विद्यते। वाक्यं वर्णपदाभ्यां च व्यतिरिक्तं न किंचन इति पदच्छेदः। न वर्णव्यतिरेकेण पदम् अन्यच्च विद्यते। वाक्यं वर्णपदाभ्यां च व्यतिरिक्तं न किंचन इति। तत्र एवमस्ति। वर्णव्यतिरेकेण अन्यत् पदं न विद्यते। अन्यत् पदं न विद्यते। कथमस्ति? वर्णव्यतिरेकेण वर्णव्यतिरेकेण इत्युक्ते वर्णव्यतिरिक्तम् इत्यर्थः। वर्णव्यतिरेकेण इत्युक्ते वर्णेभ्यः भिन्नं तदेव वर्णव्यतिरिक्तं। वर्णव्यतिरिक्तम् इत्यर्थः। वर्णव्यतिरेकेण वर्णव्यतिरिक्तम् अथवा वर्णेभ्यः भिन्नम् इत्यर्थः। अन्यत् पदं न विद्यते। अर्थात् वर्णव्यतिरेकेण पदं च अन्यत् न विद्यते इत्युक्ते वर्णेभ्यः अन्यत् विशिष्टं किमपि पदम् इति किमपि अस्ति इति नास्ति।
तथा नास्ति इति वदति। अर्थात् वर्णव्यतिरिक्तं पदं नास्ति, तथा केवलं भासते तथा नास्ति। तदेव वर्णव्यतिरेकेण अन्यत् पदं न विद्यते, भिन्नं पदं नास्ति। वर्णपदाभ्यां व्यतिरिक्तं किंचन वाक्यं च न, भिन्नं किमपि वाक्यमपि नास्ति। वर्णव्यतिरिक्तं पदं नास्ति, वर्णपदव्यतिरिक्तं किमपि वाक्यमपि नास्ति, केवलं वर्णमेव सत्यमस्ति। तदेव वर्णव्यतिरेकेण पदं नास्ति, वर्णपदव्यतिरेकेण किं नास्ति, वाक्यमपि नास्ति। तस्मात् वर्णं नित्यं, वर्णः नित्यः इति लभ्यते। तत्र वर्णस्फोटवादिनः मीमांसकाः, वर्णाः नित्याः इति तेषां मतं। वर्णाः नित्याः इति तेषां मतं। पदं नाम केवलं वर्णानां समूहः, तेषां सिद्धान्ते। पदं नाम किमस्ति, वर्णानां समूहः, पदम् इति तेषां मतम्। अनन्तरं इत्युक्ते वर्णसमूहः पदं, तादृशपदानां समूहः वाक्यम्। एवं पश्यामः चेत् पदं वाक्यं एतत् सर्वं वर्णाः एव भवन्ति, मिनिमम यूनिट वर्ण। अन्य सर्वं केवलं भावना, अन्य सर्वं संकल्पः, वस्तुतः सत्यं नास्ति इति तेषां मतं। तस्मादेव वर्णस्फोटवादिनः मीमांसकाः इत्युच्यन्ते। तेषां शाब्दबोधे वर्णस्य प्राधान्यं, वर्णस्फोटवादिनः। एतत् केवलं मीमांसकानां मतं। वैयाकरणाः तथा नास्ति। वैयाकरणाः अखण्डवाक्यस्फोटवादिनः। वैयाकरणानां मतं भिन्नं। वैयाकरणाः अखण्डवाक्यस्फोटवादिनः भवन्ति वैयाकरणाः। अन्य सर्वं, अतः प्रकृतिप्रत्ययेषु ये वर्णाः भवन्ति ते, पदेषु ये प्रकृतिप्रत्ययाः भवन्ति ते, वाक्ये यत् कारकं पदं यत् सर्वम् अस्ति, यत् किमपि तत् सर्वं काल्पनिकम् अस्ति इति वैयाकरणानां मतम्। अन्य सर्वं काल्पनिकम् अस्ति। केवलम् अखण्ड वाक्यस्फोटः सत्यम्। अन्य सर्वं तत्र यत् प्रकृतिषु ये वर्णाः भवन्ति, पदेषु ये प्रकृतिप्रत्ययभेदाः भवन्ति, वाक्ये ये पदानि सन्ति यानि, एतत् सर्वं वस्तुतः काल्पनिकमस्ति इति वैयाकरणानां मतं। तर्हि पूर्वं मीमांसकानां मतम् आदौ प्रतिपादितं। मीमांसकानां मतम् आदौ प्रतिपादितं, ते वर्णनित्यवादिनः, वर्णस्फोटवादिनः इति। तदेव इदानीं द्विसप्ततितमकारिकायाः आशयः। एषापि कारिका अत्यन्त सरला कारिका। वैयाकरणानाम् अखण्डवाक्यस्फोटो नाम मतं, तर्हि अग्रिमकारिकया पुनः आरम्भं करोति। पदेन वर्णा विद्यन्ते इति। एतस्याः कारिकायाः एतावदेव विवरणमस्ति। इतोपि तत्र अधिकं विवरणं किमपि नास्ति, एवं सामान्यविवरणमस्ति। नित्याः वर्णाः तान्येव पदं वाक्यं च इति तेषां सारांशः। वर्णातिरिक्तं पदं
अथवा पदातिरिक्तं वाक्यं वा तथा किमपि नास्ति। केवलं वर्णः एव वस्तुतः सत्यमस्ति। तावदेव तत्र वक्तव्यमस्ति एतस्मिन् विषये। अस्तु, पदस्य अन्वयम् एकवारं पुनरपि पश्यामः। वर्णव्यतिरेकेण अन्यत् पदं न विद्यते। वर्णपदाभ्यां व्यतिरिक्तं किञ्चन वाक्यं च न इति, किञ्चन वाक्यमपि न भवति इति तावदेव। पठामि एकवारं। न वर्णव्यतिरेकेण वर्णव्यतिरेकेण पदमन्यच्च विद्यते। पदमन्यच्च विद्यते। वाक्यं वर्णपदाभ्यां च वाक्यं वर्णपदाभ्यां च व्यतिरिक्तं न किञ्चन। व्यतिरिक्तं न किञ्चन। तर्हि एवं 70, 71, 72 इति कारिकात्रयं मीमांसकानां मतम् उपस्थापितम्। तदनन्तरं 73, 74 370, 470 श्लोकद्वयं वैयाकरणानां मतानुसारं वाक्यस्य एकत्वम् अनन्तरं तस्य व्यवहारः इति कारिकाद्वयं 73, 74। तस्मिन् विषये एव अहम् आरम्भं कृतवान्। किं 73 विषये अहम् आरम्भं कृतवान्। किम् आरम्भं कृतवान्? वैयाकरणाः अखण्डवाक्यस्फोटवादिनः प्रकृतिप्रत्ययेषु ये वर्णाः भवन्ति, पदेषु ये प्रकृतिप्रत्ययाः भवन्ति, वाक्ये ये कारकाणि भवन्ति, एतत् सर्वं काल्पनिकम् इति वैयाकरणमतम् उपस्थापयितुम् अग्रिमा कारिका अस्ति। पदेन वर्णा विद्यन्ते वर्णेष्ववयवान च वाक्यात् पदानामत्यन्तं प्रविवेको न कश्चन। पदेन वर्णा विद्यन्ते वर्णेष्ववयवान च वाक्यात् पदानामत्यन्तं प्रविवेको न कश्चन। एवं तत्र पदच्छेदः पदे न वर्णाः विद्यन्ते वर्णेषु अवयवाः न च वाक्यात् पदानाम् अत्यन्तं प्रविवेकः न कश्चन इति पदच्छेदः। कथमस्ति? पदे न वर्णाः विद्यन्ते वर्णेषु अवयवा न च वाक्यात् पदानाम् अत्यन्तं प्रविवेको न कश्चन इति। तत्र एवमस्ति। पदे इत्युक्ते पदेषु वर्णाः न विद्यन्ते। अर्थात् पदे वर्णाः न विद्यन्ते। वर्णाः इत्युक्ते पदे प्रकृतिः वा प्रत्ययो वा किमपि नास्ति इत्याशयः। किमपि नास्ति इत्यर्थः। अर्थात् केवलं तदेव तत्र वदति पदे किं नास्ति इति। पदे वर्णाः न विद्यन्ते। पदे वर्णाः न विद्यन्ते अर्थात् पदे न प्रकृतिः
न प्रत्ययः अस्ति अर्थात् पदे वर्णाः न विद्यन्ते। वर्णेषु अवयवापि न। वर्णेषु अवयवः यदा उदाहरणाय वर्णेषु पुनः अवयवः यदा उदाहरणं पश्यामः ऋकारः औकारः इत्यादिषु तत्र रेफादे ऋकारे रेफः इव श्रूयते एक अवयवः इव। तदनन्तरम् अथवा औ इत्यत्र अकारः उकारः इति अवयवौ श्रूयते औ इति वदामः। औ इति वदामः चेत् औ इति वर्णः तस्य एवम् अकारः इति एकः अवयवः औकारः इति अपरः उकारः इति अपरः अवयवः इति तथा नास्ति। केवलं प्रतीतिः अस्ति। ऋकार उकारादिषु प्रतीयमाना अपि अवयवाः अवयवसदृशाः रेफादयः न च विद्यन्ते। ऋ इति श्रुत्वा तत्र कश्चन रेफः इव दृश्यते श्रूयते परन्तु तथा नास्ति तत् सत्यं नास्ति इति। तदेव वर्णेषु पश्य तत्र अस्ति वर्णेषु किमस्ति वर्णेषु ऋकार औकारादिषु प्रतीयमाना अपि अवयवाः अवयवसदृशाः रेफादयः न च विद्यन्ते इति वदति। तत्र भिन्नम् इति नास्ति। एतत् वाक्यं बहु महत्त्वपूर्णमस्ति। न च विद्यन्ते। एवं पदे प्रतीयमाना अपि वर्णाः न विद्यन्ते। वर्णेषु अवयवः न पदे अपि वर्णाः न विद्यन्ते इति। तर्हि पदे वर्णाः न विद्यन्ते वर्णेषु अवयवाः च न। प्रकृतिप्रत्ययेषु यदा वयं प्रकृतिप्रत्ययेषु अवयवरूपेण वर्णाः अपि न सन्ति। यदा ऐकारः औकारः इत्यादि सन्त्यक्षराणि इति तत्र पुनः अकारः इकारः इव अवयवः इव अकारः उकारः अवयव इव औकारे ऐकारे अकारः एकारः इव अवयव इव अकार ओकार इति अवयव इति औकारे इत्यादि यद् दृश्यते तादृश अवयवाः अपि न सन्ति इत्याशयः। अवयवाः अपि न सन्ति। वर्णेषु अवयवाः अपि न भवन्ति। एवं वाक्यात् पदानाम् अत्यन्तं प्रविवेकः कश्चन न। एवं वाक्यात् पदानां वाक्येभ्यः पदानां यदा वर्णे अवयवः इव पदे वर्णाः इव वाक्यात् पदानाम् अत्यन्तं प्रविवेकः किञ्चित् अवान्तरभागः अर्थात् वाक्ये एवं एतदेतद् भिन्नं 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 पदमिति विशिष्य कश्चन अवान्तरभेदः तथा नास्ति। अवान्तरभागः नास्ति। एवं वाक्यात् पदानाम् अत्यन्तं प्रविवेकः कश्चन न भिन्नं नास्ति। तर्हि किं किम् उक्तं तत्र पदे वर्णाः न विद्यन्ते वर्णेषु अवयवाः च न। एवं वाक्यात् पदानाम् अत्यन्तं प्रविवेकः कश्चन न। एवं वाक्यात् पदानां पार्थक्यं पृथक् सत्ता कश्चन न विद्यते इत्यर्थः। वाक्यात् भिन्नं किञ्चित् पदम् इति वाक्यात् भिन्नं किञ्चित् पदम् इति पृथक् सत्ता कश्चन पृथक् सत्ता न विद्यते। इत्युक्ते वाक्यसत्ता अस्ति वाक्यसत्तातिरिक्तसत्ता शून्यत्वं वाक्यसत्तातिरिक्तसत्ता शून्यत्वस्य पदे प्रतिपादनात् पदं तथा अस्ति। वाक्यसत्तातिरिक्तसत्ता शून्यमस्ति। वाक्यसत्ता अस्ति तदतिरिक्त अन्य कापि सत्ता नास्ति। न अवयवसत्ता अस्ति
न वर्णसत्ता अस्ति न पदसत्ता अस्ति, केवलं का सत्ता अस्ति, वाक्यसत्ता अस्ति। तदेव अखण्डवाक्यस्फोटवादिनः वैयाकरणाः इति उच्यन्ते। कारणं वाक्यमेव अत्यन्तं प्रधानम् इति, तेन कारणेन एव वाक्यपदीयम् इति उच्यते। वाक्यकाण्डं तदन्तिमं तदेव महत्त्वपूर्णमस्ति। वाक्यपदीयम् इति वाक्यशब्दस्य पदवाक्यम् इति किमर्थं न दत्तं, वाक्यपदीयम् इति किमर्थं दत्तं? तर्हि पदम् इति लघु यूनिट् अस्ति, तदनन्तरं पुनः वाक्यम् इति भवति खलु। तर्हि किमर्थं पदवाक्यम् इति न उक्त्वा, पदवाक्ये इति न उक्त्वा वाक्यपदीयम् इति किमर्थं? तर्हि तस्य आशयः वैयाकरणाः अखण्डवाक्यस्फोटवादिनः, अखण्डवाक्यस्फोटम् अस्ति तेषाम्। अन्यत् किमपि नास्ति, अन्यत् सर्वं शून्यं, मिथ्या। वर्णः मिथ्या, वर्णेषु अवयवः मिथ्या, वाक्ये पदानि मिथ्या, तत्सर्वं पदानां मिथ्यात्वं बोधितम्। वाक्ये प्रदीयमानानि पदानि, पदे प्रदीयमाना वर्णाश्च न सन्ति इति यावत्, तदेव एतस्य सारांशः। वाक्ये प्रदीयमानानि पदानि, पदे प्रदीयमानाः वर्णाः च न सन्ति इति यावत्, न सन्ति इति। तदेव अत्र किञ्चित् विवरणम् उक्तं। पश्यतु, इदमत्र तत्त्वं वर्णाः पदानि च असत्यानि, वाक्यमेव तु अक्रमम् अपूर्व अपरमेकं नित्यं सत्यं। तस्मिन्नेव अतत्त्वभूता वर्णपदरूप निर्भासाः क्रमवत्यः बुद्धयः उत्पद्यन्ते। न परमार्थतः वर्णाः पदं च नाम न किञ्चित् व्यञ्जकसादृश्यात् तु शब्दान्तरग्रहण अभिमानः। बहु महत्त्वपूर्णमस्ति। किमर्थं? वर्णाः पदानि च असत्यानि, सत्यं नास्ति। वाक्यमेव तु अक्रमम् अपूर्व अपरम् एकं नित्यं सत्यम्, अन्यत् किमपि सत्यं नास्ति। तस्मिन्नेव अतत्त्वभूतो वर्णपदा रूपनिर्भासः, सत्यं नास्ति परन्तु निर्भासः, भासते, वर्ण इव पद इव एवं तत्र भासते, वस्तुतः सत्यं नास्ति। क्रमवत्यौ बुद्धयः उत्पद्यन्ते, अर्थात् वर्णरूपेण बुद्धिः उत्पद्यते, पदरूपेण बुद्धिः उत्पद्यते, परन्तु न परमार्थतः वर्णाः पदं च नाम न किञ्चित् व्यञ्जकसादृश्यात् शब्दान्तरग्रहणाभिमानः। केवलं दृश्यते एवमेव, परन्तु सत्यं नास्ति इत्यर्थः। न अनेकावयवं वाक्यं पदं वा स्फुटवादिनाम् इति अस्माकं सिद्धान्तः। कथं? न अनेकावयवं वाक्यं, न अनेकावयवं वाक्यं। यथा एकस्मिन् वाक्ये अनेक अवयवः इति तु नास्ति एव। न अनेकावयवं वाक्यं पदं वा स्फुटवादिनाम्। तावदेव अस्ति, एतस्मिन् विषये विवरणं कर्तव्यम्। तावदेव अस्ति, तावदेव। अस्तु, अन्वयं पश्यामः। पदे न वर्णाः विद्यन्ते, वर्णेषु अवयवाः न च, वाक्यात् पदानाम् अत्यन्तं प्रविवेकः न कश्चन इति। तावदेव अस्ति। पठामः एकवारं। पदेन वर्णा विद्यन्ते, वर्णेष्ववयवा न च, वाक्यात् पदानामत्यन्तं प्रविवेको न कश्चन।
प्रविवेको न कश्चन। अस्तु, इदानीम् अद्य वयम् अत्र तिष्ठामः। अन्यत् किञ्चित् कार्यमपि अस्ति अद्य। रेकार्डिङ्ग्